श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं सप्तविंशः सर्गः। सारणो वानराणां प्रत्येकं नामनिर्देशपूर्वकं तत्पराक्रमं वर्णयति। तां सुते संप्रवक्ष्यामि प्रेक्षमानस्य प्यूतपान् राघवार्ते पराक्रांता येन रक्षन्ति जीवितं स्निग्धायस्य बहुव्यामा दीर्घलाङ्गूलमाश्रिताः ताम्राः पीता सीता श्वेता प्रकीर्णा घोरकर्मणः प्रगृहीता प्रकाशन्ते सूर्यस्येव सुरसमरीचयः पृथिव्यां चानुकृष्यन्ते हरो नामैष वानरः यं पृष्ठतोऽनुगच्छन्ति शतशोश्च सहस्रशः वृक्षानुदम् उद्यम्य सहसा लङ्कारोहण तत्पराः यूतपा हरिराजस्य किङ्करा समुपस्थिताः नीलानिव महामेघान् स्तिष्ठतो यांस्तु पश्यसि असितान् जनकसङ्काशान् युद्धे सत्यपराक्रमान् असङ्ख्येयान् निर्देश्यान् परं पारमिवोदधे पर्वतेषु च ये केचित् विषयेषु नदीषु च एते त्वामभिवर्तन्ते राजनृक्षाः युसुदारुणाः येषां मध्ये स्थितो राजा भीमाक्षो भीमदर्शनः पर्जन्यैव जीमूतैः समन्तात् परिवारितः वृक्षवन्तं गिरिश्रेष्ठम् अद्यास्ते नर्मदां पिबन् सर्वर्क्षाणामधिपाति अधिपति धूम्रो नामैव यूतपः यवीयानस्य तु भ्राता पश्यैनं पर्वतोपमं भ्रात्रा समानो रूपेण विशिष्टस्य पराक्रमे स एष जाम्बवान् नाम महायूतपयूतपः प्रशन्तो गुरुवर्ती च गुरुवर्ती च सम्प्रहारेष्वव मर्षणः एतेन साह्यं तु महत्कृतं शक्रस्य धीमता देवासुरे जाम्बवता लब्धाश्च बहवो वराः आरुह्य पर्वताग्रेभ्यो महाब्रविपुलाः शिलाः मुञ्चन्ति विपुलाकाराणां मृत्योरुत् द्विजन्ति च राक्षसानां ससदृशः पिशाचानां च रोमशाः एतस्य सैन्या बहवो विक्रन्त्यामितौजसः येन अभिसङ्ख्य संरब्धं प्लवमानयवस्थितं प्रेक्षन्ते वानरा सर्वे स्थितं यूतपयूतपं एष राजन् सहस्राक्षं पर्युपास्ते हरीश्वरः बलेन बलसंयुक्तो रम्यो नामैष यूतपः यस्थितं योजने शैलं गच्छन् पार्श्वेन सेवते ऊर्ध्वं तथैव कायेन गतः प्राप्नोति योजनं यस्मात् परमं रूपं चतुष्पात्सु न विद्यते श्रुतः सन्नादने नाम वानराणां पितामहः येन युद्धं तदा दत्तं रणे शक्रस्य धीमता पराजयश्च न प्राप्तः सोऽयं यूतपयूतपः यस्य विक्रममाणस्य शक्रस्येव पराक्रमः एष गन्धर्वकन्यायाम् उत्पन्नः कृष्णवर्त्मना तदा देवासुरे युद्धे साहार्थं त्रिदिवौकसां यत्र वै श्रवणो राजा जम्बूसुमनि सुपनिविषेवते यो राजा पर्वतेन्द्राणां बहुकिन्नरसेविनां विहारसुखदो नित्यं भ्रातुस्ते राक्षसाधिप तत्रैष रमते श्रीमान् बलवान् वानरोत्तमः युद्धेष्वकन् कत्तनो नित्यं क्रतनो नाम यूतपः मृतः कोटिसहस्रेण हरीणां समवास्थितः एषैव शंसते लङ्का स्वेन नीकेन मर्दितुम् यो गङ्गामनुपर्योति अनुपर्योति
अनुपर्येति त्रास संगजयूतपान् हस्तिनां वानराणां च पूर्व वैरमनुस्मरन् एष यूतपतिर्नेता गर्जन् गिङ्गुहाशयः गजान् रोधयते वन्यानारु आरुजंशमहीरुहान् हरीणां वाहिनी मुख्यो नदीं हैमवती मनु अशीरबीजमाश्रित्य मन्दरं पर्वतोत्तमं रमते वानरश्रेष्ठो दिवि शक्रैव स्वयं येनं शतसहस्राणां सहस्रमभिवर्तते वीर्यविक्रमदृप्तानां नर्दतां बाहुशालिनां स एष नेता चैतेषां वानराणां महात्मनां स एष दुर्धरो राजन् प्रमाती नाम यूतपः वातेनेवोद्धतं मेघं यमेन मनुपश्यसि अनीकमपि संरब्धं वानराणां तरस्विनां उद्धूतमरुणाभासं पवनेन समन्ततः विवर्तमानं बहुशो बहुलं रजः एते सितमुखा घोरा गोलाङ्गूला महाबलाः शतं शतसहस्राणि दृष्ट्वा वै सेतुबन्धनं गोलाङ्गूलं महाराज गवाक्षं नाम यूतपम् परिवार्याभिनर्दन्ते लङ्कामर्दितुमोजसा भ्रमराचरिता यत्र सर्वकालफलद्रुमाः यं सूर्यस्तुल्यवर्णाभम् अनुपर्योति पर्वतं यस्य भासा सदा भान्ति तद्वर्णा मृगपक्षिणः यस्य प्रस्थं महात्मानो न त्यजन्ति महर्षयः सर्वकामफलवृक्षा सर्वे फलसमन्विताः मधूनि च महारानि यस्मिन् पर्वतसत्तमे तत्रैष रमते राजन् रम्ये काञ्चन पर्वते मुख्यो वानरमुख्यानां केसरी नाम यूतपः षष्टिगिरिसहस्राणि रम्या काञ्चन पर्वताः तेषां मध्ये किरिवरस्त्वमिवानघराक्षसां तत्रैके कपिला श्वेतस्ताम्रास्यां मधु पिङ्गलाः निवसन्त्यन् अतिमगिरौ अतीक्ष्ण दंष्ट्रा नकायुगाः सिंहा इव चतुष्दंष्ट्रा व्याघ्रा इव दुरासदाः सर्वे वैश्वानरसमा ज्वलदाशी विशोपमाः सुदीर्घाच्छितलाङ्गूला मत्तमादङ्गसन्निभाः महापर्वतसङ्काशा महाजीमूतनिस्वनाः वृत्तपिङ्गलनेत्राहि महाभीमगतिस्वनाः मर्दयन्तीव ते सर्वे तस्तुर्लङ्कां समीक्ष्यते एष चैषामधिपतिर्मध्ये तिष्ठति वीर्यवान् जयार्ति नित्यमादित्यम् उपतिष्ठति वीर्यवान् नाम्ना पृथिव्यां विख्यातो राजस् शतबलीति यः एषैवां शंसते लङ्कां स्वेनानीकेन मर्दितुं विक्रान्तो बलवान् शूरः पौरुषे स्वे व्यवस्थितः रामप्रियार्थं प्राणानां दयां न कुरुते हरिः राजो गवाक्षो गवयो नलो नीलश्च वानरः एकैकमेव योधानां कोटिभिर्दशभिर्वृतः तथान्ते वानरश्रेष्ठा विन्ध्यपर्वतवासिनः न शक्यन्ते बहुत्वात्तु सङ्ख्यातुं लघुविक्रमाः सर्वे महाराज महाप्रभावा सर्वे महाशैलनिकाशकायाः सर्वे समर्था पृथिवीं क्षणेन कर्तुं प्रविद्वस्त विकीर्ण शैलाम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे सप्तविंशः सर्गः।